इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री सिडनी संवादं सम्बोधयन् पञ्च डिजिटल परिवर्तनानां जनसूचना पारिस्थितिकी तन्त्र डिजिटल प्रविधि प्रयोग लाभप्रदानानां च समुल्लेखं कृतवान्। अद्य औषध क्षेत्रस्य नवाचार शिखर सम्मेलनस्य दृश्य श्रव्य प्रणालिकया उद्घाटनं प्रधानमन्त्री कृतवान्। उक्तवान् च यत् भारतीय औषध उद्योगः देशस्य आर्थिक उन्नतेः मुख्यं कारणभूतम्। प्रधानमन्त्री उक्तवान् सर्वकारस्य प्रयासैः समर्थनेन च बैंकिंग क्षेत्रस्य स्थिति सुदृढा जाता। उच्चतम न्यायालयः बाल दुष्कर्म प्रकरणे पॉक्सो अधिनियमान्तर्गतं शारीरिक स्पर्श सम्बद्धस्य बम्बई उच्च न्यायालयस्य निर्णयं निरस्तीकृतवान्। अपि च राष्ट्रव्यापि सूच्यौषधीकरण अभियानान्तर्गतं प्रायशः सार्धचतुर्दश कोट्योत्तर एकाब्ज संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वस्थतामितिश्च समभिवर्ध्य 98.28% जाता। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीम् अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी सिडनी संवादे भागं गृहीतवान्। सः सर्वेषां लोकतान्त्रिक देशानां आवाहनं कुर्वन् उक्तवान् यत् क्रिप्टो करेन्सी इति नूतन मौद्रिक प्रथाम् अभिलक्ष्य सर्वैः एकीभूय निर्णयो स्वीकर्तव्यः, यतोहि अस्याः मुद्रायाः असमीचीन हस्तैः नियन्त्रणे कृते सति यूनां भविष्यम् अन्धकारमयं भवितुं शक्नोति। श्रीमान् मोदी उक्तवान् यत् लोकतन्त्रीय व्यवस्थायां डिजिटल क्षेत्रे च अग्रणी भूतत्वेन भारतदेशः अन्ताराष्ट्रिय स्तरे समृद्ध्यै सुरक्षायै च स्वसहयोगिभि समं कार्य निष्पादनाय तत्परः अस्ति। सिडनी संवादं सम्बोधयन् प्रधानमन्त्री मोदी उक्तवान् यत् अस्मल्लोकतान्त्रिक व्यवस्थया जनसांख्यिक्या आर्थिक समृद्ध्या च एषा डिजिटल क्रान्तिः पल्लविता जाता। सः उक्तवान् यत् देशस्य यूनां नवाचारेण तेषाम् उद्यमशीलतया च एषा क्रान्तिः सशक्ता जाता। श्रीमान् मोदी उक्तवान् यत् डिजिटल युगेन अस्मदीया जीवनशैली परिवर्तिता अस्ति, अनेन राजनीतिः अर्थव्यवस्था समाजश्च पुनः परिभाषिताः जाताः। सः उक्तवान् यत् संप्रभुतायाः प्रशासनस्य आचारनीतेः विधेः अधिकारस्य सुरक्षायाश्च क्षेत्रेष् केचन नूतन प्रश्नाः समुत्पन्नाः सन्ति। प्रधानमन्त्री उक्तवान् यत् भारतदेशः भविष्यस्य निर्माणाय प्राक्तनान् संकटान् अवसरत्वेन परिवर्तयन्नस्ति। सिडनी संवादः अस्य मासस्य 17 दिनांकात् आरभ्य 21 दिनांकं यावत् प्रचलिष्यति। अस्यायोजनम् ऑस्ट्रेलिया देशस्य कूटनैतिक संस्थानस्य उपक्रमत्वेन विहितमस्ति। प्रधानमन्त्री नरेन्द्रमोदी औषध यन्त्र निर्माणस्य क्रियात्मकतायाः च क्षेत्रे नवाचाराय बलं प्रदत्तवान्। प्रधानमन्त्री अद्य औषध क्षेत्रस्य नवाचार शिखर सम्मेलनस्य दृश्य श्रव्य प्रणालिकया उद्घाटनं कृतवान्। प्रधानमन्त्री उक्तवान् यत् भारतीय औषध उद्योगः देशस्य आर्थिक उन्नतेः मुख्यं कारणभूतमस्ति। कोविडकाले भारतीय औषध क्षेत्रस्य भूमिकां निरूपयन् प्रधानमन्त्री उक्तवान् यत् एषः उद्योगः परिस्थित्यनुगुणं स्वसामर्थ्यं प्रदर्शितवान् वर्धितवान् च। रसायनोर्वरकमन्त्री मनसुख मांडवीयः अपि अस्मिन्नुपलक्ष्ये समुपस्थितः आसीत्। द्विदिवसात्मक सम्मेलने अस्मिन् 12 सत्राणाम् आयोजनं भविष्यति, तथा च 40 राष्ट्रियाः अन्ताराष्ट्रियाश्च वक्तारः भिन्नेष् विषयेष् स्वविषयोपस्थापनं करिष्यन्ति।
प्रधानमन्त्री उक्तवान् सर्वकारस्य प्रयासैः समर्थनेन च बैंकिंग क्षेत्रस्य स्थिति सुदृढा जाता। प्रधानमन्त्री उक्तवान् यत् गतेष् सप्तष् वर्षेष् सर्वकारस्य प्रयासैः अद्य बैंकिंग क्षेत्रं सुदृढां स्थितिम् आप्तवदस्ति। तेनोक्तं यत् अद्य वित्तकोषाणां स्थितिः पूर्वस्मात् उत्तमा अस्ति। नवदेहल्यां ऋणस्य निर्बाध प्रवाहार्थं आर्थिक विकासार्थं च जाते सम्मेलने प्रधानमन्त्री उक्तवान् यत् देशस्य विकास यात्रायां एतादृशोऽपि कालः आगच्छति यदा एषः सोत्साहं संकल्पात् सिद्धिं प्राप्नोति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair इति चलदूरभाषीय तन्त्रांशे उपलब्धो भविष्यति। उच्चतमन्यायालयः बालदुष्कर्म प्रकरणे पॉक्सो अधिनियमान्तर्गतं शारीरिक स्पर्श सम्बद्धस्य बम्बई उच्चन्यायालयस्य निर्णयं निरस्तीकृतवान्। विवादितेऽस्मिन् निर्णये उच्चन्यायालयेन पॉक्सो अधिनियमस्य सप्तमानुच्छेदान्तर्गतं आवश्यकमस्तीति कल्पितमासीत्। न्यायमूर्तेः उदय उमेश ललितस्य एस रविन्द्र भट्टस्य त्रिवेदी बेलायाः च खण्डपीठेन उक्तं यत् एतादृशी ईहा एव अपराधस्य श्रेण्याम् आयाति। एतादृक्ष् घटनास् शारीरिकं स्पर्शं प्रासांगिकं नास्ति। खण्डपीठः उक्तवान् यत् विधिः तस्य मूल प्रासांगिकतया परिभाषितव्यः। शीर्षन्यायालयेन एतदपि उक्तं यत् विधेः अप्रासांगिक व्याख्यया विधायिकायाः सत्प्रयासाः निरर्थकाः भविष्यन्ति। राष्ट्रव्यापि सूच्यौषधीकरण अभियानान्तर्गतं प्रायशः सार्ध चतुर्दश कोट्युत्तर एकाब्ज संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वास्थ्यमन्त्रालयः उक्तवान् यत् प्रायशः सार्ध त्रिसप्तति लक्ष संख्याकेभ्यः जनेभ्यः विगत चतुर्विंशति होरास् सूच्यौषधानि सन्ति दत्तानि। अस्मिन्नेव कालखण्डे प्रायशः द्वादश सहस्र जनाः नूतनत्वेन संक्रमिताः जाताः। सक्रिय प्रकरणानि अपचीय एकप्रतिशतात् अपि न्यूनानि सञ्जातानि। आहत्य सम्प्रति आराष्ट्रे एकोनत्रिंशत् सहस्रादपि न्यूनसंख्याकाः जनाः उपचाराधीनाः सन्ति। स्वस्थतामितिश्च समभिवर्ध्य 98.28 प्रतिशतात्मिकी अस्ति। विगतेष् चतुर्विंशति होरास् सपादैक 11,000 प्राय जनाः स्वस्थाः अभवन्। ब्रिटिश कोलम्बियायाः कैनेडियन पश्चिमराज्ये चक्रवात कारणात् आपत्कालः उद्घोषितः। राज्यस्य सशस्त्रसेनाः सर्वत्र रक्षाकार्येष् सन्ति रताः। प्रधानमन्त्री जस्टिन ट्रूडो सहायं सम्प्रार्थितवान् तथा च उक्तवान् सेनाः पुनर्निर्माणे सहयोगं करिष्यन्ति। प्राशासनिकाः कथितवन्तः प्राकृतिक आपदां मुख्यं कारणं वातावरण परिवर्तनम् अस्ति। नवदेहल्यां प्रगति मैदाने भारतीय अन्ताराष्ट्रिय व्यापार मेलापकस्य आयोजनं क्रियते। श्वस्तनादारभ्य अस्योद्घाटनं जनसामान्येभ्यः विधीयते। अवसरोऽयं मासस्य अस्य 27 दिनांकं यावत् स्थास्यति। मेलापकस्य पूर्वतनीयाः 5 दिवसाः वणिजेभ्यः आसन्। कोविड महामारीम् अभिलक्ष्य मेलापकस्य विगतवर्षे आयोजनं निरस्तीकृतमासीत्। अस्य वर्षस्य च मेलापकस्य मूलभूत विषयः अस्ति आत्मनिर्भरं भारतम्, यत्र बिहारः अस्य वर्षस्य प्रतिभागी प्रदेशः वर्तते। तत्रैव उत्तरप्रदेश झारखण्डौ च विशेषतया ध्यातव्यौ राज्यौ स्तः। एतस्मिन् मेलापके भारतस्य वैदेशिकानां च 1,500 प्रदर्शिन्यः सन्ति, येषु विभिन्न प्रकारकाणि उत्पादनानि सेवाश्च प्रदर्शिताः सन्ति। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री सिडनी संवादं सम्बोधयन् 5 डिजिटल परिवर्तनानां समुल्लेखं कृतवान्। अद्य प्रधानमन्त्री औषध क्षेत्रस्य नवाचार शिखर सम्मेलनस्य उद्घाटनं कृतवान् इति वार्ताः।